तपस्वं भगिनी इदानीम् अस्य समारोपस्य विषयप्रवर्तनाय आहूयन्ते डॉक्टर रघुवीर प्रसाद शर्मा महोदयः। धन्यवाद ज्योति महोदय। यह देवी सर्वभूतेषु वाक् रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। मंचे विराजमानाः अस्य कार्यक्रमस्य मुख्य अतिथि महोदयाः, मुख्य वक्ता महोदयाः, समादरणीयाः मम PhD गुरु प्रोफेसर श्रीधर महोदयाः, केंद्रीय संस्कृत विश्वविद्यालयस्य 18 परिसराः सन्ति। सर्वेषां परिसराणां ये व्याकरण विभागः अस्ति, व्याकरण शाखा अस्ति, तस्य अधिष्ठाता एते सन्ति। सौभाग्यम् अस्माकं यत् व्युत्पत्तिवाद सदृशस्य कठिन विषयस्य अपि सरलतया पाठनं महोदयस्य वैशिष्ट्यं वर्तते। अस्माकं दर्शन विभाग विश्वविद्यालये तस्य पूर्व प्रोफेसर महोदयाः, बिस्सा महोदयाः, अस्माकं संस्कृत भारत्याः अध्यक्षवर्याः श्रीमन्तः हरिशंकर भारद्वाज महोदयः, जाम्बवंत की प्रतीक्षा इति पुस्तकम् आसीत्। इदमिदानीं नूतनः कविता संग्रहः अपि प्रकाशितः भवति। तद् मानस उपरि अस्ति। शीतप्रसादी इति नाम्ना भगवत्कृपया आगामी मासे एव समागमिष्यति। पुनः अस्य आश्रमस्य पुनः महामण्डलेश्वर महोदयाः, समादरणीयः ज्ञानेश्वरपुरी महोदयः, समक्षे विराजमानः संस्कृत भारत्याः कार्यकर्तारः, प्रांत सदस्याः, दायित्ववन्तः शिवचरण महोदयाः, महेश जी, योगेश जी, आदरणीय हजारी जी, विनोद जी, रामेश्वर जी, अस्माकं अन्ये ये छात्राः सन्ति, संतोष जी, सुभाष जी अपि तत्र सन्ति। वस्तुतः संस्कृत भारती विषये किञ्चित् वदामि पूर्वं। संस्कृत भारती 81 वर्षात् आरभ्य एव संस्कृतं कथं समाजे आगच्छेत् तदर्थं प्रयत्नरता अस्ति। किमर्थं कथम् एषा एतस्मिन् मार्गे सम्प्रवृत्ता इत्यस्य अपि एका कथा अस्ति। तिरुपति विश्वविद्यालये, तिरुपति विद्यापीठे एका संगोष्ठी आसीत् संस्कृत विषयम् अवलम्ब्य एव। तिरुपति विद्यापीठे बहवः छात्राः भवन्ति, पुनः भिन्न विषयाणाम् अपि भवन्ति। महासभागारः आसीत्, संस्कृतस्य अपि छात्राः आसन्, इंजीनियरिंग इत्यादि विषयाणाम् अपि छात्राः आसन्। तत्र अस्माकं कश्चन एकः संस्कृत प्रोफेसर तस्यां सभायाम् उक्तवान् यत् संस्कृत भाषा मृतभाषा अस्ति। समक्षे ये उपविष्टा आसन् छात्रा, तेषु एकः छात्रः अपि शिक्षाशास्त्री मध्ये आसीत्। स उत्थाय उक्तवान्, महोदय भवान् असत्यं वदति। बहु उत्तम उच्चस्तरीया सभा आसीत्। तत्र मञ्चे यः आसीत् स उक्तवान् संस्कृतं मृतभाषा अस्ति। समक्षे एकः बालकः उत्तिष्ठति, स वदति, महोदय भवान् असत्यं वदति। यावत् काल पर्यन्तम् अयं जनः भूमौ जीवति तावत् काल पर्यन्तं संस्कृतं मृतभाषा नास्ति, यतोहि अहं संस्कृतं वदामि। मंचे विराजमानः स वदति, भवता वदनेन किं भवति? कति जनाः वदन्ति? कोटिशः लक्षशः अर्बुदजनाः पृथिव्यां सन्ति, भवान् एकः अस्ति। भवतः भाषणेन संस्कृतं जीवति इति तथा न भवितुमर्हति इति व्यङ्ग्यं कृतवान्। किम् अन्यपि वक्तुं शक्नुवन्ति? जीवने वक्तुं शक्नुवन्ति, बालकाः वक्तुं शक्नुवन्ति। सः बालकः तत्रैव सङ्कल्पं कृतवान् यत् अहं सङ्कल्पं करोमि, इतः परं समाजे जनाः संस्कृतं वदिष्यन्ति, मातृभाषा यस्य बालकस्य अस्ति तादृशः बालकः समाजे आगमिष्यति इति धारणां कृत्वा ततः निर्गतः। तस्य पृष्ठे एकः इतोपि बालकः गतः। द्वौ बालकौ, एकस्य नाम चमुकृष्णशास्त्री, द्वितीयस्य नाम जनार्दन हेगडे। जनार्दन हेगडे केवल एकाकी पुत्र एव आसीत् पितरौ। तदा किञ्चित् कालानन्तरं गृहं गतवान्। एषः चमुकृष्ण महोदय पृष्टवान्, भवान्, अहं तु इदानीं गृहत्यागं कृतवान्, आजीवनं संस्कृताय कार्यं करिष्यामि इति प्रण मया स्वीकृतः वर्तते। भवान् गृहजनान् पृच्छतु। तो स पितरौ गतवान्, तत्र गत्वा पृष्टवान्, अहम् एवं गच्छामि ते न इति उक्तवन्तः। तथापि सः चमुकृष्णशास्त्री महोदयेन सह गतः। तदा आरभ्य संस्कृत भारत्याः कार्यक्रमः हिन्दूप्रतिष्ठानमध्ये सर्वप्रथमम् आरब्धम्। माननीय सूर्यराव महोदयः तत्र आसीत्, सूर्यनारायणराव महोदयः। तेषां सन्निधौ सम्भाषणशिबिराणाम् आरम्भः अभवत्। शनैः शनैः कार्यस्य प्रसारः अभवत्। 40 वर्षाणि प्रायः भवन्ति। एषु वर्षेषु कार्यस्य तादृशः विस्तारः जातः यत् इदानीं बहवः बालकाः तादृशाः सन्ति। प्रति प्रान्तं
ये मातृभाषा येषां मातृभाषा संस्कृत वर्तते, संस्कृतगृहस्य निर्माणं सञ्जातं, ग्रामस्य निर्माणं सञ्जातं, संस्कृता एतत् सर्वम् अभवत्। तथापि मम मनसि 25-26 वर्षाणि अतीतानि संस्कृतभारत्याः सम्पृक्तः अस्मि। 1994 मध्ये प्रथमं वर्गम् अहं कृतवान् आसम्, तो 30 वर्षाणि प्रायः सञ्जातानि सन्ति। मम एतावदपि अयम् अस्ति यत् यथा संस्कृतं समाजे भवेत् तथा न आगता। मुख्यधारायां मध्ये संस्कृतस्य प्रवेशः कथं भवेत्? इदानीम् अस्माकं नूतनशिक्षानीतिः या अस्ति तत्र शिक्षानीतौ एतद् स्पष्टम् अस्ति यत् यस्य कस्यापि धाराया शाखाया अध्ययनं भवति तस्यां शाखायां विद्यमाना विषयः संस्कृते कीदृशः वर्तते इत्यस्मिन् विषये एक चैप्टर भवेत्, एकः पाठः भवेत्। अस्माकं इंडियन नॉलेज सिस्टम यदस्ति तत्र भारतीय परंपरा कीदृशी वर्तते इति संसारः जानीयात्। तदर्थं प्रयत्नः चलति। संस्कृतस्य गुणवत्तां सर्वे स्वीकुर्वन्ति, वैभवं सर्वे स्वीकुर्वन्ति, संस्कृतस्य वैदुष्यं सर्वे स्वीकुर्वन्ति, वैचित्र्यं सर्वे स्वीकुर्वन्ति, किन्तु संस्कृतं मुख्यधारायां नास्ति। कुत्र दोषः सञ्जातः? अस्माभिः किं करणीयं, किम् अवशिष्टम् अस्ति यद् वयं कुर्मः तेन संस्कृतं मुख्यधारायाम् आगच्छेत्। सर्वे यं कमपि वयं वदामः संस्कृतं भवतु इति सर्वेषां निष्ठा, तथापि न भवति। तो तदर्थं कीदृशः प्रयत्नः अपेक्षितः? इदानीं जनाः इच्छन्ति, भारते यावन्तः इच्छन्ति विदेशे ततोपि अधिकाः इच्छन्ति, पठन्ति सतत। वयं कोरोना मध्ये दृष्टवन्तः, अस्माकम् ऑनलाइन क्लास मध्ये वैदेशिकाः अपि आगतवन्तः, अस्माकम् IIT जनाः अपि आगतवन्तः, रुड्कीतः, पिलानीतः, भिन्नभिन्नवर्गाणां वयम् आयोजनं कृतवन्तः। अस्माकम् अधिकारिणां वर्ग हरिशंकर भारद्वाज महोदयानां सन्निधौ एव एकस्य वर्गस्य आरम्भं वयं कृतवन्तः। तत्र अधिकारिणः एव आसन्, IAS जनाः आसन्, RS जनाः आसन्, अधिवक्तारः आसन्। तादृशं कार्यं चलति, तथापि वयं यद् इच्छामहे तत् किमर्थं न आगच्छति, अस्माकं या इच्छा वर्तते सा कथं न पूर्णा भवति इति विषये अस्माकम् इदानीमपि किञ्चित् करणीयं वर्तते। तद्दृष्ट्या इयं संगोष्ठी स्थापिता वर्तते। कार्यं कथं पथि आगच्छेत् तदर्थम् अस्माकं योजना कीदृशी भवेत्, वयं कुत्र परिवर्तनं कुर्मः येन समाजे तीव्रगत्या अयं संस्कृतस्य प्रभावः प्रसारितः भवेत्, तदर्थम् अयं संगोष्ठी आयोजिता वर्तते। वस्तुतः आधुनिकयुगं न पुरातनयुगमपि एतादृशम् आसीत्। अर्थं प्रदानं भवति सर्वदा, अर्थेन सह पुनः राजाश्रयेण सह यस्य संयुक्तता भवति तस्यैव समाजे प्रसारः झटिति भवति। वयं दृष्टवन्तः अपि, जैन धर्म भवतु, बौद्ध धर्म भवतु अथवा अन्य कः अपि सम्प्रदायः भवतु, राज्य आश्रय यदा प्राप्त तदा तस्य वृद्धि बहु तीव्रगत्या सञ्जाता। संस्कृतं राज्याश्रयात् बहिः अभवत्, तथापि इदानीमपि अस्तित्वे वर्तते। एतस्य विद्वांसः ये सन्ति भिन्नभिन्नविषयाणां, ते इदानीमपि स्वकीय विषयम् अवलम्ब्य कार्यं कुर्वन्तः सन्ति इति अस्माकं सौभाग्यं, यतोहि विषयस्य लोपः न जातः। इदानीमपि वयम् एतद् वक्तुं शक्नुमः यत् संस्कृते निहितानां शाखानाम् इदानीमपि अध्ययनाध्यापनं भवति। विज्ञानशाखा इदानीं किञ्चित् दूरे गता, किन्तु गणितशाखा इदानीं विद्यमाना अस्ति। अस्माकं पुरीशङ्कराचार्य सम्माननीय जगद्गुरव निश्चलानन्दमहोदय ये वैदिकगणितविषयम् अवलम्ब्य यत् पुस्तकं लिखितवन्तः, तस्मिन् सन्दर्भे विश्वस्य ख्यातनां गणितज्ञाः तेषां समीपे आगच्छन्ति, अध्ययनं कुर्वन्ति। ज्योतिषविषये अपि प्रकाण्डविद्वांसः सन्ति। इदानीं राजनीतिकालः अस्ति, सर्वे जनाः राजनीतिज्ञाः ज्योतिषजनानां समीपे गत्वा पृच्छन्ति, तत् सर्वं कुर्वन्ति। सर्वविध योग्यता अस्यां भाषायां वर्तते, तथापि मुख्यधारायाम् आनेतुम् अस्माकं प्रयत्नः इदानीमपि अपेक्षते। तदर्थं वयं चिन्तनं कुर्मः इति धिया इयं संगोष्ठी स्थापिता वर्तते। अहं चिन्तयामि, मम विश्वासः अस्ति अत्र ये विद्वांसः सन्ति ते तथा किमपि मार्गं निर्देशयन्ति येन अस्माकम् अयं कार्यं सहजतया सम्पादितुं भवेत्, सफलः भवेत्। अतः अहं पुनः भवताम् अत्र आगमने अस्माकं मार्गदर्शनं भवन्तः करिष्यन्ति इति चिन्तयित्वा भवतां पुनः हार्दिकम् अभिनन्दनं करोमि, स्वागतं करोमि। धन्यवादः।